नारायणीयं 23வது दशकं चित्रकेतु सरितं प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनं व्यदितसर्गविवृत्तिकामः आविर्बभूवि तततालसदष्टबाहुः तस्मै वरं ददितताञ्च वधूमसिग्नीं तस्यात्मजास्वयुतमे स पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासं ऋषये समुमोच शापं भक्तोऽतुमस्तु ऋषि अनुग्रहमेव मेने षष्ट्या तदो दुहितृभिसृजत कुलौगान् दौहित्रसूनुरततस्य स विश्वरूपः त्वत्स्तोत्रवर्मितम् अजाभयत् इन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्शूरसेनविषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसप्रभावात् लब्ध्वैकपुत्रमत तत्र हते सपत्नी शङ्कैरमुह्यत् अवसस्तव माययासौ तं नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदस्य सुदस्य जीवं खस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्चनविदो नृपतिं न्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्ध्वा दोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां सहि सप्तरात्रे लब्ध्वाप्यकुण्डमति अन्वभजद्भवन्तं तस्मै मृणालधवलेन सहस्रशीर्षा रूपेण बद्धनुतिसिद्धगणावृतेन प्रादुर्भवन्न चरितोऽनुतिभिः प्रसन्नो दत्त्वाप्स्मदत्वम् अनुगृह्य तिरो ददात त्वद्भक्तमौलिरतसोऽभिसलक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामं शङ्काभयन् गुणगणं तव सुन्दरीभिः शङ्कादिरेकरहितो ललितं चचार अत्यन्तशङ्कविलयाय भवत्प्रणुन्नः नूनं स्वरूप्य गिरिमाप्यमहत्समाजे निस्सङ्गमङ्गकृतवल्लभमङ्गजारिं तं शङ्करं परिहसन् उमयाभिषेपे निस्सम्भ्रमस्वयम् अयाचितशापमोक्षः वृद्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वगदने समरे विचित्रं शत्रोरपि ब्रह्ममपास्य कदः पदं ते त्वत्सेवनेन तिदिरीन्द्रवधोऽत्यथापि तान् प्रत्युतेन्द्रसुहृतो मरुदोऽपि लेपे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वम् अवमां पवनालये स गुरुवायूरप्पा चरणं सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा।